नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चमध्यायात् समुद्धृतः 17तमः श्लोकः अहमत्र पठामि। तद्बुद्धयस्तदात्मानः तन्निष्ठा तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। अथ श्लोकस्य पदच्छेदः। तद्बुद्धयः तदात्मानः तन्निष्ठाः तत्परायणाः गच्छन्ति अपुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। अनन्तरम् अन्वयः। तद्बुद्धयः तदात्मानः तन्निष्ठाः तत्परायणः ज्ञाननिर्धूतकल्मषाः अपुनरावृत्तिं गच्छन्ति। अन्ते श्लोकस्य सारांशश्च। परमात्मानं ज्ञातवन्तः, परमात्मा एव अहमिति सत्यं साक्षात्कृतवन्तः, परमात्मनि निष्ठाः, तदेव परमलक्ष्यमिति मन्वानाः योगिनः स्वज्ञानेन पापम् अपाकृताः सन्तः पुनर्जन्मरहितं परमपदं प्राप्नुवन्ति इति श्लोकस्य सारांशः। धन्यवादः।